एकस्मिन् अरण्ये एकः सिंहः अवसत्। सः सर्वेभ्यः मृगेभ्यः शक्तिशाली आसीत्। सः प्रतिदिनं स्वस्य स्थानात् बहिः आगत्य अन्यान् मृगान् अमारयत्। तस्मात् सिंहात् सर्वे मृगाः भीताः आसन्। तस्मात् सर्वे तं सिंहं दृष्ट्वा भोः किमर्थम् अस्मान् सर्वान् मारयति? भवतः आहारार्थं वयं प्रतिदिनम् एकं मृगम् अस्मत् प्रेषयामः इति अवदन्। एकस्मिन् दिने शशकस्य पर्यायः आसीत्। सः चतुरः शशकः विलम्बेन अगच्छत्। तस्मात् सिंहः अतीव कोपितः अपृच्छत्, रे मूढ शशक, किमर्थं त्वं विलम्बेन आगच्छ? शशकः उत्तरम् अयच्छत्, भोः सिंहः, आगमनमार्गे एकस्मात् कूपात् भवतः सदृशः अन्यः सिंहः मां ग्रहीतुम् आगतः। तस्मात् सिंहात् आत्मानं रक्षयित्वा अहम् आगतः। तस्मात् कारणात् एव विलम्बेन आगच्छम् इति। तत् श्रुत्वा कोपितः सिंहः, कः अयं मदपेक्षया बलवान् सिंहः? मह्यं प्रदर्शय, तम् अहं मारयित्वा अनन्तरं त्वां खादयिष्यामि इति अवदत्। शशकः गुहाय बहिः गत्वा कूपं प्रदर्शितवान्। अत्र एव सः सिंहः अस्ति, अन्तः पश्यतु। सिंहः कूपस्य अन्तः स्वस्य प्रतिबिम्बं दृष्ट्वा तदेव अन्यः सिंहः इति अचिन्तयत्। तं हन्तुं कूपस्य अन्तः अपतत्, मरणं च प्राप्नोत्। ततः चतुरः शशकः सुखेन अन्यमृगैः सह जीवनम् अकरोत्।